नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाटकवाङ्मयस्य एकपञ्चाशद्भागस्य अवशिष्टनाटकस्य द्वितीयभागस्य विषये वयम् आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। कादम्बरी कल्याण नाटके कति अंकाः सन्ति? अष्टाङ्काः। नरसिंहानुजाः विश्वनाथः कानि नाटकानि अरचयत्? सौगन्धिकाहरणव्यायोगाः, चन्द्रकला नाटिका च। धूर्तसमागमप्रहसनस्य रचयिता कः? ज्योति ईश्वरः। कविशेखरः इत्युपाधिं कः नाट्यकारः अवाप्नोत्? ज्योतीश्वरः अथवा ज्योति ईश्वरः। उन्मत्तराघव नाटकं कः रचितवान्? भास्करः। उन्मत्तराघवे नाटके कति अंकाः सन्ति? एकाङ्कः। विक्रमोर्वशीय नाटकस्य चतुर्थाङ्कम् अनुसृत्य रचितस्य नाटकस्य नाम किम्? उन्मत्तराघवम्। उन्मत्तराघवे उन्मत्तः कः? राघवः इत्युक्ते रामः। उन्मत्तराघवे सीता प्राप्त्युपायं कः मुनिः अवदत्? अगस्त्यमुनिः। भास्करस्य उन्मत्तराघवातिरिच्य इतोपि कः उन्मत्तराघवं नाटकं व्यरचयत्? इत्युक्ते भास्करात् अतिरिच्य इतोपि कः कविः उन्मत्तराघव नाटकम् अरचयत्? उत्तरम् विजयनगरस्य राज्ञः हरिहरस्य पुत्रः विरूपाख्यः। विरूपाख्यस्य उन्मत्तराघवे नाटके कति अंकाः सन्ति? एकाङ्कः। विरूपाख्यस्य उन्मत्तराघवं नाटकं कीदृशं नाटकम् उच्यते? प्रेक्षणक नाटकम्। विरूपाख्यस्य उन्मत्तराघव नाटके सीतापहारकः कः? लक्ष्मणः। विरूपाख्यस्य उन्मत्तराघव नाटके लक्ष्मणः कम् आक्रम्य मारयति रावणम्? अद्य एतावत्पर्यन्तम् एकपञ्चाशत् भागस्य विषये वयम् आलोचनां कृतवन्तः। एतावत्पर्यन्तं नाटकवाङ्मयस्य विषयं वयम् आलोचनां कृतवन्तः। इतः परम् अन्यविषयस्य आलोचना अस्माभिः करिष्यते। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।